గోవింద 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 देवा वै यथा दर्शै यज्ञानाहरन्ता योऽग्निष्टोमम् य उक्थ्यम् योतिरात्रम् ते सहैव सर्वे वाजपेयमपश्यन् ते अन्योन्यस्मै नातिष्ठन्ता अहमनेन यजा इति ते ब्रुवन् आजिमस्य धावामेति तस्मिन्नाजिमधावन् तं बृहस्पतिरुदजयत् तेनायजता सस्वाराज्यमगच्छत् तमिन्द्रो ब्रवीत् मामनेन याजयेति तेनेन्द्रमयाजयत् सोऽग्रं देवतानां पर्ययीत् अगच्छत् स्वाराज्यम् अधिष्ठन्तास्मै ज्येष्ठ्याय य एवं विद्वान् वाजपेयेन यजते गच्छति स्वाराज्यम् अग्रगं समानानां पर्येति तिष्ठन्ते स्मै ज्येष्ठ्याय स वा एष ब्राह्मणस्य चैव राजन्यस्य च यज्ञः यद्वा एतं वाजपेय इत्याहुः वाजाप्यो वा एषः वाजगृह्येतेन देवा ऐप्सन् सोमो वै वाजपेयः यो वै सोमं वाजपेयं वेद वाज्ये वैनं पीत्वा भवति आस्य वाजी जायते अन्नं वै वाजपेयः य एवं वेद अत्यन्नम् आस्यान्नादो जायते ब्रह्म वै वाजपेयः य एवं वेद अतिब्रह्मणान्नम् आस्य ब्रह्मा जायते वाग्वै वाजस्य प्रसवः य एवं वेद करोति वाचा वीर्यम् ऐनं वाचा गच्छति अपिवधीं वाचं वदति प्रजापतिर्देवेभ्यो यज्ञान् व्यादिशत् स आत्मन्वाजपेयमधत्त तं देवा अब्रुवन् एष वामयज्ञः यद्वाजपेयः अप्येव नोऽत्रास्त्विति तेभ्य एता उज्जितिः प्रायच्छत् तावा एता उज्जितयो व्याख्यायन्ते यज्ञस्य सर्वत्वाय देवतानामनिर्भागाय देवा वै ब्रह्मणश्चान्नस्य च शमलमपाघ्रन् यद्ब्रह्मणः शमलमासीत् सा गाथा नाराशग्रस्य भवत् यदन्नस्य सा सुरा तस्माद्गायतश्च मत्तस्य च न प्रतिगृह्यम् यत्प्रतिगृह्णीयात् शमलं प्रतिगृह्णीयात् सर्वा वा एतस्य वाचो वरुद्धाः यो वाजपेययाजी या पृथिव्यां याग्नौ या रथन्तरे यान्तरिक्षे या वायौ या वामदेव्ये या दिवि या दित्ये या बृहति याप्सुषधीषु या वनस्पतिषु तस्मात् वाजपेययाज्यार्त्विदीनः सर्वा ह्यस्य वाचो वरुद्धाः देवा वै यदन्यैर्ग्रहैर्यज्ञस्य नावारुन्धत तदधिग्राह्यैरधिगृह्यावारुन्धत तदधिग्राह्यानामधिग्राह्यत्वम् यदधिग्राह्या गृह्यन्ते यदेवान्यैर्ग्रहैर्यज्ञस्य नावरुन्धे तदेवतैरधिगृह्यावरुन्धे पञ्चगृह्यन्ते पान्तो यज्ञः यावानेव यज्ञः तमाप्त्वा वरुन्धे सर्व ऐन्द्रा भवन्ति
एकथैव यजमान इन्द्रियम् दधति सप्तदश प्राजापत्याग्रहा गृह्यन्ते सप्तदश प्रजापतिः प्रजापतेराप्त्यैः एकयर्चा गृह्णाति एकथैव यजमाने वीर्यम् दधाति सोमग्रहागिश्च सुराग्रहागिश्च गृह्णाति एतद्वै देवानाम् परममन्नम् यत्सोमः एतन्मनुष्याणाम् यत्सुरा परमेनैवास्मान्नाद्येनापरमन्नाद्यमवरुन्धे सोमग्रहान् गृह्णाति ब्रह्मणो वा एतत्तेजः यत्सोमः ब्रह्मण एव तेजसा तेजो यजमाने दधाति सुराग्रहान् गृह्णाति अन्नस्य वा एतच्छमलम् यत्सुरा अन्नस्यैव शमलेन शमलं यजमानादपहन्ति सोमग्रहागिश्च सुराग्रहागिश्च गृह्णाति पुमानिर्वै सोमः श्रीसुरा तन्मिथुनम् मिथुनमेवास्य तद्यज्ञे करोति प्रजननाय आत्मानमेव सोमग्रहैः स्पृणोति जायागुंसुराग्रहैः तस्मात् वाजपेययाद्यमुष्मिन् लोके स्त्रियगुं सम्भवति वाजपेयाभिजितगृह्यस्य पूर्वे सोमग्रहा गृह्यन्ते अपरे सुराग्रहाः परोक्षगुं सोमग्रहान् साधयति पश्चादक्षगुं सुराग्रहान् पापमस्य सस्य विधत्यै एष वै यजमानः यत्सोमः अन्नगुं सुरा सोमग्रहागिश्च सुराग्रहागिश्च व्यतिषजति अन्नाद्येनैवैनं व्यतिषजति सम्पृतस्थम् भद्रेण भृङ्क्तेत्याह अन्नं वै भद्रम् अन्नाद्येनैवैनगुं सृजति अन्नस्य वा एतच्छमलम् यत्सुरा पाप्मेव खलु वै शमलम् पाप्मना वा एनमेतच्छमलेन व्यतिषजति यत्सोमग्रहागिश्च सुराग्रहागिश्च व्यतिषजति विवृतस्थमिमा पाप्मना भृङ्क्तेत्याह पाप्मनैवैनगुं शमलेन व्यावर्तयति तस्माद्वाजपेययाजीभूतो मेध्यो दक्षिण्यः प्रामुद्रमति सोमग्रहैः अमुमेव तैर्लोकमभिजयति प्रत्यङ्सुराग्रहैः इममेव तैर्लोकमभिजयति प्रतिष्ठन्ति सोमग्रहैः यावदेव सत्यम् तेन सूयते वाजसृभ्यः सुराग्रहान् हरन्ति अमृतेनैव विषगुं सगुं सृजति हिरण्यपात्रम् मधो पूर्णम् ददाति मधव्योऽसानीति एकधा ब्रह्मण उपहरति एकथैव यजमान आयुस्तेजो दधाति ब्रह्मवादिनो वदन्ति नाग्निष्टोमो नोक्थ्यः न षोडशीनातिरात्रः अथ यस्माद्वाजपेये सर्वे यज्ञक्रतवो वरुध्यन्त इति पशुभिरिति ब्रूयात् आनेयम् पशुमालभते अग्निष्टोममेव तेनावरुन्धे ऐन्द्राग्नेनोक्थ्यम् ऐन्द्रेण षोडशिनः स्तोत्रम् सारस्वत्यातिरात्रम् मारुत्या बृहदस्तोत्रम् एतावन्तो वै यज्ञक्रतवः तान् पशुभिरेवावरुन्धे आत्मानमेव स्पृणोत्यग्निष्टोमेन प्राणापानामुख्येन वीर्यगुं षोडशिनः स्तोत्रेण वाचमतिरात्रेण प्रजाम् बृहदस्तोत्रेण इममेव लोकमभिजयत्यग्निष्टोमेन अन्तरिक्षमुख्येन सुवर्गम् लोकगुं षोडशिनः स्तोत्रेण देवयानानेव पथ आरोहत्यति रात्रेण नागगुं रोहति बृहदस्तोत्रेण तेज एवात्मन् धत्तः ज्ञेयेन पशुना ओजो बलमैन्द्राग्नेन
इन्द्रियमैन्द्रेण वाचकं सरस्वत्या उभावेव देवलोकं च मनुष्यलोकं च अभिजयति मारुत्या वशया सप्तदश प्राजापत्यान् पशूना लभते सप्तदश प्रजापतिः प्रजापतेराप्त्यै श्यामा एकरूपा भवन्ति एवमिव हि प्रजापतिः समृद्ध्यै तान् पर्यज्ञकृतानुत्सृजति मरुतो यज्ञमजिघागुंसन् प्रजापतेः तेभ्य एताम् मारुतीम् वशामालभत तयैवैनानशमयत् मारुत्या प्रचर्य एताम् संज्ञमयेत् मरुत एव शमयित्वा एतैः प्रचरति यज्ञस्याघाताय एकधा वपाजहोति एकदेवत्या हि एते अथो एकथैव यजमाने वीर्यम् दधाति नैवारेण सप्तदश शरामेणैतरिः प्रचरति एतत्पुरोणाशाक्येते अथो पशूनामेव छिद्रमपि दधाति सारस्वत्योत्तमया प्रचरति वाग्वै सरस्वती तस्मात् प्राणानाम् वागुत्तमा अथो प्रजापतावेव यज्ञम् प्रतिष्ठापयति प्रजापतिः वाक् अपन्नदति भवति तस्मान्मनुष्याः सर्वाम् वाचम् वदन्ति सावित्रम् जहोति कर्मणः पुरस्तात् कस्तद्वेदेत्याहुः यद्वाजपेयस्य पूर्वं यदपरमिति सवितुप्रसूत एव यथा पूर्वं कर्माणि करोति सवने जुहोति आक्रमणमेव तत्सेतुं यजमानः कुरुते सुवर्गस्य लोकस्य समष्ट्यै वाचस्पतिर्वाचमध्यस्वदाति न इत्याह वाग्वै देवानाम् पुरान्नमासीत् वाचमेवास्मान्नग्यस्वदयति इन्द्रस्य वज्रोऽधिवाग्रघ्न इति रथमुपावहरति विदित्यै वाजस्य नु प्रथमे मातरम् महीमित्याह यच्छैवेयम् यच्छास्यामधि तदेवावरुन्धे अथो तस्मिन्नेवोभयेऽभिषिच्यते अप्सन्तरमृतमप्सुभेषजमित्यश्वान् फल्पूरयति अप्सुवा अश्वस्य तृतीयम् प्रविष्टम् तदनुवेनन्वप्लवते यदप्सुपल्पूलयति यदेवास्याप्सु प्रविष्टम् तदेवावरुन्धे बहुवा अश्वमेध्यमुपगच्छति यदप्सुपल्पूलयति मेध्यानेवैनान् करोति वायुर्वाक्तामनुर्वाक्तेत्याह एतावा एतम् देवता अग्रे अश्वमयुञ्जन् ताभिरेवैनान् युनक्ति सवस्योच्चित्यै यजुषायुनक्तिव्यावृत्यै अपान्नपादागृहे मन्निति सम्माष्टि मेध्यानेवैनान् करोति अथो स्तौत्येवैनानादिगुंसरिष्यतः विष्णुक्रमान् क्रमते विष्णुरेव भूत्प्रेमान् लोकानभिजयति वैश्वदेवो वैरथः अङ्गोऽङ्ग्यङ्गामभितो रथय्या विद्याः या एव देवता रथे प्रविष्टाः ताभ्य एव नमस्करोति आत्मनो नास्ति अशमरथम् भावुकोऽस्य रथो भवति य एवम् वेद देवस्याह गुंसभितुः प्रथमे बृहस्पतिना वाजदिता वाजञ्जेषविद्याः सवितुप्रसोद एव ब्रह्मणा वाचमुज्जयति देवस्याह गुंसभितुः प्रथमे बृहस्पतिना वाजदिता वरिष्ठन्नागगुं रहेयमित्याह सवितुप्रसोद एव ब्रह्मणा वरिष्ठन्नागगुं रोहति चात्वालेन सचक्रन्निमितगुं रोहति अथो वा अङ्गिरस उत्तमाः सुवर्गम् लोकमायन् साक्षादेव यजमानः सुवर्गम् लोकमेति आवेष्टयति वज्रो वैरथः वज्रेणैव दिशोऽभिजयति वाजिना पुंसामगायते अन्नम् वै वाजः अन्नमेवावरुन्धे वाचो वष्पदेवेभ्यो वाक्रामत्
तद्वनस्पतीन् प्राविशत् सैषा वाग्वनस्पतिषु वदति या दुन्दुभौ तस्माद्दुन्दुभिः सर्वा वाचोऽपि वदति दुन्दुभीन् समाघ्नन्ति परमा वा एषा वाक् या दुन्दुभौ परमयैव वाचावरां वाचमवरुन्धे अथो वाच एव वर्ष्मयजमानोऽवरुन्धे इन्द्राय वाचं वदतेन्द्रं वाचं जापयतेन्द्रो वाचमजयदित्याह एष वा एतर्हीन्द्रः यो यजते यजमान एव वाचमुज्जयति सप्तदश प्रव्याधानाजिन्धावन्ति सप्तदशग्रस्तोत्रं भवति सप्तदश दीयन्ते सप्तदश प्रजापतिः प्रजापतेराप्त्यै अर्वासि सप्तिरसि वाद्यसीत्याह अग्निर्वार्वा वायुः सप्तिः आदित्यो वाजी एताभिरेवास्मै देवताभिर्देव रथं युनक्ति प्रष्टिवाहिनै युनक्ति प्रष्टिवाही वै देवरथः देवरथमेवास्मै युनक्ति वाजिनो वाजन्धावत काष्ठां गच्छतेत्याह सुवर्गो वै लोकः काष्ठाः सुवर्गमेव लोकयन्ति सुवर्गं वा एते लोकयन्ति याजिन्धावन्ति प्राञ्चो धावन्ति प्रागिवै सुवर्गो लोकः चतुर्भिरनुमन्त्रयते चत्वारि छन्दागुंसि छन्दोभिरेवैनान् सुवर्गं लोकं गमयति प्रवा एतेऽस्माल्लोकाच्यवन्ते यदाजिन्धावन्ति उदञ्च आवर्तन्ते अस्मादेव तेन लोकान् नयन्ति रथविमोचनीयं जुहोति प्रतिष्ठित्यै आमावाजस्य प्रथमोजगम्यादित्याः अन्नं वै वाजः अन्नमेवावरुन्धे यथा लोकं वा एतौ उज्जयन्ति याजिन्धावन्ति कृष्णलं वाजसृभ्यः प्रयच्छति यमेव ते वाजं लोकमुज्जयन्ति तं परिक्रीयावरुन्धे एकधा ब्रह्मण उपहरति एकथैव यजमाने वीर्यं दधाति देवा वा ओषधीष्वाजिमयोः ता बृहस्पतिरुदजयत् स नीवारान्निरवृणीत तन्नीवाराणान्नीवारत्वं नैवारश्चरुर्भवति एतद्वै देवानां परममन्नं यन्नीवाराः परमेणैवास्मा अन्नाद्येनावरमन्नाद्यमवरुन्धे सप्तदश शरावो भवति सप्तदश प्रजापतिः प्रजापतेराप्त्यै क्षीरे भवति ऋतमेवास्मिन् दधाति सर्पिष्वान् भवति मेध्यत्वाय बृहस्पत्यो वा एष देवतया यो वा जपेयेन यजते बृहस्पत्य एष धनुः अश्वान् सरिष्यतः ससृशश्चावघ्रापयति यमेव ते वाजं लोकमुज्जयन्ति तमेवावरुन्धे अजीजिवतवनस्पतिन्द्रं वाजं विमुच्य ध्वमिति दुन्दुभीन विमुञ्चति यमेव ते वाजं लोकमिन्द्रियं दुन्दुभय उज्जयन्ति तमेवावरुन्धे तार्क्यं यजमानं परिधापयति यज्ञो वै तार्क्यम् यज्ञेनैवैभगुं समर्थयति दर्भमयं परिधापयति पवित्रं वै दर्भाः पुनात्येवैनं वाजं वा एषोपरुत्सते यो वाजमेयेन यजते ओषधयः खलु वै वाजः यद्दर्भमयं परिधापयति वाजस्यावरुध्ये जायते सुवोरोहावेत्याः पत्न्या एवैष यज्ञस्यान्वारम्भो न वत्सित्यै सप्तदशारज्ञयोपो भवति सप्तदश प्रजापतिः प्रजापतेराप्त्यै तूपरश्चतुरश्रेद्भवति गौधूमञ्चशालम् न वा एते गृहयो नयवाः यद्गोधूमाः एवमिव हि प्रजापतिः समृद्ध्यै अथो अमुमेवास्मै लोकमन्नवन्तं करोति वासोभिर्वेष्टयति एष वै यजमानः यद्यूपः सर्वदेवत्यं वासः सर्वाभिरेवैनं देवताभिः समर्थयति
अथो आक्रमणमेव तत्सेतुं यजमानः कुरुते सुवर्गस्य लोकस्य समष्ट्यै द्वादशमाजप्रसवीयानि जुहोति द्वादशमासाः संवत्सरः संवत्सरमेव प्रीणाति अथो संवत्सरमेवास्मा उपदधाति सुवर्गस्य लोकस्य समष्ट्यै दशभिः कल्पैरोहति न भवै पुरुषे प्राणाः नाभिर्दशमी प्राणानेव यथा स्थानं कल्पयित्वा स्वर्गं लोकमेति एतावद्वै पुरुषस्य स्वं यावत् प्राणाः यावदेवास्यास्ति तेन सह सुवर्गं लोकमेति सुवर्देवागुम्मकन्मेत्याह सुवर्गमेव लोकमेति अमृता भूमेत्याह अमृतमिव हि सुवर्गो लोकः प्रजापते प्रजा भूमेत्याह प्राजापत्यो वा अयं लोकः अस्मादेव तेन लोकान्नैति समहं प्रजया सम्मया प्रजेत्याह आशिषमेवैनामाशास्ते आसपुटेर्घ्नन्ति अन्नं वा इयम् अन्नाद्येनैवैनगुं समर्थयन्ति ऊषैर्घ्नन्ति एते हि साक्षादन्नम् यदोषाः साक्षादेवैनमन्नाद्येन समर्थयन्ति पुरस्तात् प्रत्यञ्चं घ्नन्ति पुरस्ताद्धिप्रतीतीनमन्नमद्यते शीर्षतो घ्नन्ति शीर्षतोऽन्नमद्यते दिग्भ्यो घ्नन्ति दिग्भ्य एवास्मा अन्नाद्यमवरुन्धते ईश्वरो वा एष परां प्रदघः यो योपगुं रोहति हिरण्यमध्यवरोहति अमृतं वै हिरण्यम् अमृतगुं सुवर्गो लोकः अमृत एव सुवर्गे लोके प्रतिष्ठति शतमानं भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति पुष्ट्यैवा एतद्रूपम् यतजा त्रिसंवत्सरस्यान्यान् पशून् परिप्रजायते वस्ताजिनमध्यवरोहति पुष्ट्यामेव प्रजनने प्रतिष्ठति सप्तान्न होमान् जुहोति सप्तभान्नानि यावन्त्येवान्नानि तान्येवावरुन्धे सप्तग्राम्या ओषधयः सप्तारण्याः उभयीषामवरुध्यै अन्नस्यान्नस्य जुहोति अन्नस्यान्नस्यावरुध्यै यद्वाजपेययास्यनवरुद्धस्याश्नीयात् अवरुद्धेन व्यर्थ्येत सर्वस्य समपदाय जुहोति अनवरुद्धस्यावरुध्यै औदुम्बरेण स्रुवेन जुहोति ऊर्ध्वान्नमुदुम्बरः ऊर्ध्व एवान्नाद्यस्यावरुध्यै देवस्य त्वादविदुःप्रसवैत्याः सविदुःप्रसून एवैनं ब्रह्मणा देवताभिरभिषिञ्चति अन्नस्यान्नस्याभिषिञ्चति अन्नस्यान्नस्यावरुध्यै पुरस्तात् प्रत्यञ्चमभिषिञ्चति पुरस्ताद्धिप्रतीतीनमन्नमद्यते शीर्षतोऽभिषिञ्चति शीर्षतोऽन्नमद्यते आमुखादन्नवस्रावयति मुखद एवास्मा अन्नाद्यं दधाति अग्नेस्त्वासाम्राज्येनाभिषिञ्चामीत्याह एष वा अग्नेः सवः तेनैवैनमभिषिञ्चति इन्द्रस्य त्वासाम्राज्येनाभिषिञ्चामीत्याह इन्द्रियमेवास्मिन्नेतेन दधाति बृहस्पतेस्त्वासाम्राज्येनाभिषिञ्चामीत्याह ब्रह्म वै देवानां बृहस्पतिः ब्रह्मणैवैनमभिषिञ्चति सोमग्रहागिष्टावदानीयानि सर्पिभ्य उपहरन्ति अमुमेव ते लोकमन्नवन्तं करोति सुराग्रहागिष्टानवदानीयानि च वाजसृभ्यः इममेव ते लोकमन्नवन्तं करोति अथो उभयेष्वेवाभिषिच्यते विनाथं कुर्वते वाजसृतः इन्द्रियस्यावरुध्यै अनिरुक्ताभिः प्रातः सवने स्तुवते अनिरुक्तः प्रजापतिः प्रजापतेराप्त्यै वाजवतीभिर्माध्यं दिने अन्नं वै वाजः अन्नमेवावरुन्धे शिबिविष्टवतीभिस्तृतीयसवने
यज्ञो वै विष्णुः पशवः शिपिः यज्ञ एव पशुषु प्रतिष्ठति बृहदन्त्यम् भवति अन्तमेवैनग्यः श्रियै गमयति बृहदम् वेत्याः प्रजावैन्द्रेण प्रजानामेवैतेन सूयते दृषदमित्याह वनस्पतयो वैद्रु वनस्पतीनामेवैतेन सूयते भुवनसदमित्याह यदा वै वसीयान् भवति भुवनमगन्निति वै तमाहुः भुवनमेवैतेन गच्छति अप्सुषदन्ताघृतसदमित्याह अपामेवैतेन घृतस्य सूयते व्योमसदमित्याह यदा वै वसीयान् भवति व्योमागन्निति वै तमाहुः व्योमैवैतेन गच्छति पृथिविषदन्तान्तरिक्षसदमित्याह येषामेवैतेन लोकानागुम् सूयते तस्माद्वाजपेययाजीन कञ्चन प्रत्यवरोहति अपि वहि देवतानागुम् सूयते नागसदमित्याह यदा वै वसीयान् भवति नागमगन्निति वै तमाहुः नागमेवैतेन गच्छति ग्रहाः पञ्चजनीना इत्याह पञ्चजनानामेवैतेन सूयते अभागुम् रसमुद्वयसमित्याह अपामेवैतेन रसस्य सूयते सूर्यरश्मिगुम् समाहृतमित्याह सुशुक्रत्वाय इन्द्रो वृत्रगुम् हत्वा असुरान् वराभाव्य सोमाभास्याम् प्रत्यागच्छत् ते पितरः पूर्वेद्युरागच्छन् पितरेण यज्ञो गच्छत् तम् देवाः पुनरयाचन्त तमेभ्यो न पुनरददुः ते ब्रुवन् वरम् वृणामहे अथवा पुनर्दास्यामः अस्मभ्यमेव पूर्वेद्युः क्रियाता इति तमेभ्यः पुनरददुः तस्मात् पितृभ्यः पूर्वेद्युः क्रियते यत्पितृभ्यः पूर्वेद्युः करोति पितृभ्य एव तद्यज्ञम् निष्क्रिय यजमानः प्रतनुते सोमाय पितृपीताय स्वधानमगित्याह पितरेवाधिसोमपीठमवरुन्धे न हि पिता प्रणीयमान आहैष सोमपीठ इति इन्द्रियम् वै सोमपीठः इन्द्रियमेव सोमपीठमवरुन्धे तेनेन्द्रियेण द्वितीयाम् जायामभ्यश्नुते एतद्वै ब्राह्मणम् पुरावाजश्रवसा विदावक्रन् तस्मात् ते द्वे द्वे जाये अभ्याक्षत य एवम् वेद अभिद्वितीयाम् जायामश्नुते अग्नये व्यवाहनाय स्वधानमहित्याह य एव पितॄणामग्निः तम् प्रीणाति तिस्र आहुतिर्जुहोति त्रिर्निदधाति षट्सम्पद्यन्ते षड्वा ऋतवः ऋतूनेव प्रीणाति तूष्णीम् मे क्षणमादधाति अस्ति वाहि षष्ठ ऋतुर्नवा देवान् वै पितॄन् प्रीतान् मनुष्याः पितरोऽनुप्रविपते तिस्राहुतिर्जुहोति त्रिर्निदधाति षट्सम्पद्यन्ते षड्वा ऋतवः ऋतवः खलु वै देवाः पितरः ऋतूनेव देवान् पितॄन् प्रीणाति तान् प्रीतान् मनुष्याः पितरोऽनुप्रविपते सकृदाच्छिन्नम् बहिर्भवति सकृति वहि पितरः त्रिर्निदधाति तृतीये वा इतो लोके पितरः तानेव प्रीणाति पराङ्गावर्तते ह्लीवाहि पितरः ओष्मणोऽध्यावृत उपास्ते ऊष्मभागाहि पितरः ब्रह्मवादिनो वदन्ति प्राश्यान्न प्राश्यामिति यत्राश्नीयात् जन्यमन्नमद्यात् प्रमायुकस्यात् यन्न प्राश्नीयात् अहविस्यात् पितृभ्यः आवृश्चेत अवघ्रेयमेव तन्नेव प्राशितन्नेवाप्राशितम् वीरम् वा वै पितरः प्रयन्तो हरन्ति वीरम् वा ददति दशाञ्छिनत्ति हरणभागा हि पितरः पितॄनेव निरवदयते उत्तर आयुषि लोमछिन्दीत पितृणागृह्ये तर्हि नेदीयः
नमस्करोति नमस्कारो हि पितॄणाम् नमो वः पितरो रसाय नमो वः पितरः शुष्माय नमो वः पितरो जीवाय नमो वः पितरः स्वधायै नमो वः पितरो मन्यवे नमो वः पितरो घोराय पितरो नमो वः य एतस्मिन् लोके स्थ युष्मागस्तेनो येऽस्मिन् लोके मान्तेनो य एतस्मिन् लोके स्थ यूयम् तेषाम् वसिष्ठा भूयास्त येऽस्मिन् लोके अहम् तेषाम् वसिष्ठो भूयासमित्याह वसिष्ठः समानानाम् भवति य एवम् विद्वान् पितृभ्यः करोति एष वै मनुष्याणाम् यज्ञः देवानाम् वा इतरे यज्ञाः येन वा एतद्पितृलोके चरति यत्पितृभ्यः करोति स ईश्वरः प्रमेतोः प्राजापत्ययर्चा पुनरैति यज्ञो वै प्रजापतिः यज्ञेनैव सह पुनरैति न प्रमायुको भवति पितृलोके वा एतद्यजमानश्चरति यत्पितृभ्यः करोति स ईश्वर आर्तिमार्तोः प्रजापतिः सा वै नन्दतमुन्नेतुमर्हतीत्याहुः यत्प्राजापत्ययर्चा पुनरैति प्रजापतिरेवैनन्दतमुन्नयति नार्तिमार्च्छति यजमानः उभयेवा एते प्रजापतेरध्यसृज्यन्त देवाश्चासुराश्च तान्न व्यजानात् इमेऽन्य इति स देवानपुंसो न करोत् तानभ्यशृणोत् तान् पवित्रेणापुनात् तान् परस्तात् पवित्रस्य व्यगृह्णात् ते ग्रहा अभवन् तद्ग्रहाणाम् ग्रहत्वम् देवता वा एता यजमानस्य गृहे गृह्यन्ते यद्ग्रहाः विदुरेणम् देवाः यस्यैवम् विदुष एते ग्रहा गृह्यन्ते एषा वै सोमस्याहुतिः यदुपापुंसुः सोमेन देवागस्तर्पयानीति खलु वै सोमेन यजते यदुपापुंसुम् जुहोति सोमेनैव तद्देवागस्तर्पयति यद्ग्रहान् जुहोति देवा एव तद्देवान् गच्छन्ति यच्चमसान् जुहोति तेनैवानुरूपेण यजमानः सुवर्गम् लोकमेति किन्वेतदग्र आसीदित्याहुः यत्पात्राणीति इयम् वा एतदग्र आसीत् मृण्मयानि वा एतान्यासन् तैर्देवानव्याहृतमगच्छन् त एतानि दारुमयानि पात्राण्यपश्यन् तान्यकुर्वत तैर्वै देव्यावृतमगच्छन् यद्दारुमयानि पात्राणि भवन्ति व्यावृतमेव तैर्यजमानो गच्छति यानि दारुमयानि पात्राणि भवन्ति अमुमेव तैर्लोकमभिजयति यानि मृण्मयानि इममेव तैर्लोकमभिजयति ब्रह्मवादिनो वदन्ति काश्चित् स्वस्थालीर्वायव्याः स्वमग्रहणीरिति देवा वै वृष्टिमजुह्रन् तस्या एते स्तना आसन् इयम् वै वृष्टिः तामादित्यादित्यस्थाल्या चतुष्पदः पशो न जुह्रन् यदादित्यस्थाली भवति चतुष्पद एव तया पशो न यजमान इमान् दुहे तामिन्द्र उक्थ्यस्थाल्येन्द्रियमदुहत् यदुक्थ्यस्थाली भवति इन्द्रियमेव तया यजमान इमान् दुहे ताम् विश्वे देवा आग्रेण स्थाल्योर्जमदुह्रन् यदा आग्रेण स्थाली भवति ऊर्जमेव तया यजमान इमान् दुहे ताम् मनुष्या ध्रुवस्थाल्यायुरदुह्रन् यद्ध्रुवस्थाली भवति आयुरेव तया यजमान इमान् दुहे स्थाल्या गृह्णाति वायव्येन जुहोति तस्मादन्येन पात्रेण पशून् दुहन्ति अन्येन प्रतिगृह्णन्ति अथो व्यावृतमेव तद्यजमानो गच्छति युवकम् सुराममश्विना नमुचा वासुरेश च विपिबानाशु भस्मति इन्द्रम् कर्म स्वावतम्
पुत्रमिव पितरा वश्विनोभा इन्द्रावतम् कर्मणातपुंसनाभिः यत्सुरामम् व्यपिपश्यतीभिः सरस्वती त्वामघवन्नभीष्णात् अहाम् यज्ञे हविरास्येते सुजीवघृतम् चमू इव सोमः वाजसनिगुम् रयिमस्मे सुवीरम् प्रशस्तम् धेहि यशसम् बृहन्तम् यस्मिन्नश्वासऋषभासवृक्षणः वशामेषावसृष्टा स आहुताः कीलालपे सोमपृष्ठाय वेधसे श्रुतामनिञ्जनयदारुमग्नये नानाहिवान् देवहितकुं सदोमिदम् वासकुं सृक्षाथाम् परमे व्योमन् सुरात्वमसि शुष्मिनी सोम एषः मामाहि गुंसे स्वायोनिमाविशन् यदत्र शिष्टगुंसि नः सुतस्य यदिन्द्रो अभिवत्सजीभिः अहम् तदस्य मनसा शिवेन सोमगुं राजानमिह भक्षयामि त्वे श्रुती अशृणवम् वितृणाम् अहम् देवानामुदमर्त्यानाम् ताभ्यामिदम् विश्वम् भुवनगुं समेति अन्तरापूर्वमपरम् च केतुम् यस्ते देववर्णका यत्र छन्दाः पाशः तन्त एतेनावयुजे यस्ते देववर्णतृष्टुप्छन्दाः पाशः तन्त एतेनावयुजे यस्ते देववर्णजगती छन्दाः पाशः तन्त एतेनावयुजे सोमो वा एतस्य राज्यमानत्वे यो राजा सन्राज्यो वा सोमेन यजते देवसुवामेतानि हवीगुंषि भवन्ति एतावन्तो वै देवानागुं सवाः त एवास्मै सवान् प्रयच्छन्ति तयेनम् पुनः सुवन्दे राज्याय देवसो राजा भवति उदस्थाद्देव्यतिर्विश्वरूपी आयुर्यज्ञपदावधात् इन्द्राय गृह्णति भागम् मित्राय वरुणाय च इयम् वा अग्निहोत्री इयम् वा एतस्य निषीदति यस्याग्निहोत्री निषीदति तामुत्थापयेत् उदस्थाद्देव्यतिरिति इयम् वै देव्यतिथिः इमामेवास्मा उत्थापयति आयुर्यज्ञपदावधादित्याः आयुरेवास्मिन् दधाति इन्द्राय गृह्णति भागम् मित्राय वरुणाय चेत्याह यथा यजुरेवैतत् अवर्तिम् वा एषैतस्य पाप्मानम् प्रतीक्षाय निषीदति यस्याग्निहोत्रिपदृष्टा निषीदति तान् दुग्ध्वा ब्राह्मणाय दद्यात् यस्याह्नन्नाद्यात् अवर्तिमेवास्मिन् पाप्मानम् प्रतिमुञ्चति दुग्ध्वा ददाति न ह्यदृष्टा दक्षिणा दीयते पृथिवीम् वा एतस्य पयप्रविशति यस्याग्निहोत्रम् दुह्यमानग्रस्कन्दति यदध्यदुग्धम् पृथिवीमसक्ता यदोषधीरप्यसरज्यलापः पयो गृहेषु पयो अग्नियासु पयो वत्सेषु पयो अस्तुरन्मयीत्याह पय एवाग्रम् गृहेषु पशुषु धत्ते अप उपसृजति अर्थिरेवैनदाप्नोति यो वै यज्ञस्यार्थेनार्तगुं सगुं सृजति उभे वैर्यार्थः आर्च्छति खलु वा एतदग्निहोत्रम् यद्दुह्यमानग्रस्कन्दति यदभिदुह्यात् आर्तेनार्तै यज्ञस्य सगुं सृजेत् तदेव यादृक्कीदृक्यहोतव्यम् अथान्यान् दुग्ध्वा पुनर्होतव्यम् अनार्तेनैवार्तै यज्ञस्य निष्करोति यद्युद्धृतस्य स्कन्देत् यत्ततो हुत्वा पुनरेयात् यज्ञम् विच्छिन्द्यात् यत्र स्कन्देत् तन्निषद्य पुनर्गृह्णीयात् यत्रैव स्कन्दति तद एवैनत् पुनर्गृह्णाति तदेव यादृक्कीदृक्यहोतव्यम् अथान्यान् दुग्ध्वा पुनर्होतव्यम् अनार्तेनैवार्तै यज्ञस्य निष्करोति विवा एतस्य यज्ञश्चिद्यते यस्याग्निहोत्रेऽधिश्रितेष्वान्तरा धावति रुद्रः खलु वा एषः यदग्निः यद्ग्रामन्वत्या वर्तयेत् रुद्राय पशूनपि दध्यात्
अपशुर्यजमानस्यात् यदपोन्वदिषिञ्चेत् अनाद्यमग्नेरापः अनाद्यमाभ्यामपि दध्यात् गार्हपत्याद्धस्मादाय इदम् विष्णुर्विचक्रमगिरि वैष्णव्यर्चाः वनीयाध्वगुंसयन्नुद्रवेत् यज्ञो वै विष्णुः यज्ञेनैव यज्ञगुंसन्तनोति भस्मना पदमपि वपति शान्तिर्यवान्ताय कल्याणमणि योगार्हपत्यं कामयते श्रियः कान्ताय कल्याणनिधये निधये